षट्षष्टितमः सर्गः यामेव रात्रिं शत्रुघ्नः पर्णशालां समाविशत् तामेव रात्रिं सीतापि प्रसूताधारकद्वयं ततो धरात्रसमये बालकामुनिधारकाः वाल्मीके प्रियमाच ुः सीताया प्रसवं शुभम् भगवन् रामपत्नी सा प्रसूतादारकद्वयम् ततो रक्षामहातेजः कुरुभूतविनाशिनीं तेषां तद्वचनं श्रुत्वा महर्षे समुपागमत् बालचन्द्रप्रतिकाशौ देवपुत्रौ महोजसौ जगामत्तत्र ददर्श च कुमारको भूतग्निं चाकरोत्ताभ्यां रक्षां वृक्षो विनाशिनीं कुशमुष्टिमुपादाय लवं चैवतो सद्विजः रक्षां रक्षाम्भूतविनाशिनीं यस्तयोः पूर्वजो जातः सकृशैर्मन्त्रसत्कृतैः निर्मार्जनीयस्तु तदा कुशः इत्यस्य नाम तत् चावरो भवेताभ्याम लवेन सुसमाहिता नेरमार जनियो वृद्धा भेर च सनामता एवं कुशलवो नाम नाता भवो यमे जातको मत्कृताभ्याम च नामभ्याम क्याते युक्त भविष्यतः तां रक्षां जगृहुस्तां च समाहिताः अकुर्वंश्च ततो रक्षां तयोर्विगतकल्मषाः तथा तां क्रियमाणां च वृद्धाभेर्गोत्रणाम च संकीर्तनं च रामस्य सीताया प्रसवौ शुभौ अर्धरात्रेतो शत्रुज्ञः श्र श्रावसुमहत्प्रियं परणशालां ततो गत्वा मात दृष्ट्येति चाब्रवीत तदा तस्य प्रहृष्टस्य शत्रुज्ञस्य महात्मनः व्यतीता वार्षिकी रात्रिः श्रावणे लघुविक्रमा प्रभाते सुमहावीर्यः कृत्वा पौर्वाह्निकीं क्रियां मणिं प्राञ्जलिरामन्त्र्य ययो पश्चान्मुखः पुनः स गत्वा यमुनातीरं सप्तरात्रोषितपथि रोशेनाम पुन्यकीर्तिनाम आश्रमेवा सम्भ्यतात् सत्तत्र मुनि भिसारधम भार्गवप्रमो कैरं रुपा कथा भीर चक्रे महायशाह स काञ्चनाद्यैर्मुनिभिः समेतैर् रघुप्रवी रघुप्रवीरो रजनीं तदानीं कथाप्रकारैर्बहुभिर्महात्मा विरामयामास नरेन्द्रसूणुः इत्याशे श्रीमद् रामायणे वाल्मीकि आदि काव्ये उत्तरकांडे षट्षष्टितमः सर्गः